श्रीगुरुभ्यो नमः हरिः ॐ आगमार्थं तु देवाङ्गमनार्थं दुरक्षतां क्रूहिन्तारवन्नित्यं देवताः वाददाञ्छनम् एष रक्षो हर श्रीमान् सर्वासविनाथः अनेन खिन्तामभ्यर्थवादजेत्तामरोहरं देहो देवालयः प्रोक्तो जीवो देवस्वाशिवः यजेर्ज्ञाननिर्माल्यं सोऽहं भावेन पूजयेत् उत्तप्तोज्ज्वलकाञ्चनैररचितं तुङ्गाङ्गरङ्गस्थलं शुद्धस्फाटिकभित्तिका विलसते स्तम्भैश्च हैवैश्वैः द्वारीश्चामररत्नराजखचितैः शोभावैः मण्डितैः तत्राज्ञैरभिचतुर्हङ्गधवलैः प्रोद्भासितैः स्वस्तिकैः मुक्ताजालविलम्बमण्टपयुधैश्च सोपानकैः नानारत्नबिम्बदैश्चकलशैरत्नशोभावकं माणिक्योज्ज्वलदीपते प्रचते लक्ष्मीविलासात्पदम् ध्यायेन्मण्टपवर्तनेषु कलशे एवविधं साधकः मण्टपं ध्यात्वा द्वारपालकपूजां करिष्ये। ॐ पूर्वद्वारे द्वारश्रीमहाधात्रेर्मविधात्रेर्मः दक्षिणद्वारे द्वारश्रीमहाचन्दानमः प्रतन्दानमः पश्चिमद्वारे द्वारश्रीमहाजजाय नमः विजयाय नमः उत्तरद्वारे द्वारश्रीमहाशङ्खनिधये नमः पुष्पनिधये नमः। द्वारपालकपूजां समर्पयामि। ओं ह्रीं परमात्माद्यशेषगुरुवारं व्यक्रमेण सूरवाताम्बुजं यावत्तावत् प्रणौमि आसनं पृथिव्याः मेरुपृष्ठऋषिः सुतलं छन्दः कूर्मो देवता आधारशक्तिकमलासनाय नमः पृथ्वीत्वया धृता लोका देवी त्वमष्टुना धृता पञ्चधारजमान् देवी पवित्रं गुरुडासनं कूर्वासनाय नमः अपसर्पन्तु ते भूता ये भूता भूमि संस्थिताः ये भूता विघ्नकर्तारस्तेन शन्धुवाद्यः तीक्ष्णतमश्रवः आकाजाकृत्वान्ततहनोपमा भैरवाय नमस्तुभ्यमनुज्ञान् धातुबर्हसे अपक्रामन्तभूताद्या सर्वे ते भूमिभारकाः सर्वेषां विरोधेन ब्रह्मगं समारभे। ॐ क्षं ब्रं ब्लं यं अस्त्राय भट ॐ गुङ्गुभ्यो नमः गङ्गणप्रदेर्महरं दुर्गाजीनमाक्षं क्षेत्रपालान्वसं सरस्वतीमापं परमात्मने नमः प्रणवस्या परब्रह्म ऋषिः देवी गायत्री छन्दः परब्रह्म परमात्मा देवता प्राणायामे योगः। ॐ भूः ॐ भुवः ॐ सुवः ॐ महः ॐ जनः ॐ तपः ॐ सत्यम्। ओमापो ज्योतिरसोपदं ब्रह्मभूर्भुवस्वरोम् ओं नमो नारायणाय। गंगाद्या सर्वतीर्थाः सन्निहिताः सन्तु श्रीगङ्गे श्रीभागीरथी तच्छंयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञप्रतिरीमि स्वस्तिरस्वनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वन्दिगातुभयशतं नो सुपरे। ओं शान्ति शान्ति शान्तिः। आत्मशरीरशुद्धिरस्तु कलशार्चनं करिष्ये। गंगे जपने चैव गोदावरी सरस्वती नर्मदे सिन्धु जलयस्मिन् सन्निधिं कलशदेवताभ्यो नमः। ध्यान आवाहनादि षोडशोपचारपूजा समर्पयामि। आत्मने नमः अंतरात्मने परमात्मने नमः गन्धपुष्पाक्षतधूपदीपनैवेद्य नमस्कारादि सर्वोपचारपूजा समर्पयामि। स्वदक्षिणदिग्भागे भूमौ चतुरस्रमण्डलं कृत्वा व्यापकमण्डलाय नमः इति सम्पूज्य प्रक्षालितमाधारं शङ्खं निधाय ॐ ॐ ॐ इति प्रणवेन जलमापूर्य शङ्खाय नमः चक्राय नमः क्षं नरषी भव ठम् अमृते भव शङ्खं चन्द्रार्कदैवत्यं मध्ये वरुणदेवता पृष्ठे प्रजापतिस्तत्र अग्रे गङ्गा सरस्वती पाञ्चजन्यायुग्भे पद्मगर्भाय धीमहि तन्नः शङ्खः प्रचोदयात् पाञ्चजन्यायुग्भे पद्मगर्भाय धीमहि तन्नः शङ्खः प्रचोदयात् पाञ्चजन्यायुग्भे पद्मगर्भाय धीमहि तन्नः शङ्खः प्रचोदयात्। शङ्खतीर्थं कलशोदकेन निक्षिप्य देवस्य मूर्धस्त्रिः प्रोक्ष्य पूजोपकरणं प्रोक्ष्य आत्मानं प्रोक्ष्य शङ्खपद्धति तन्तोजं स्थापितं केशवोपरि मङ्गलग्नमनुष्याणां प्रहत्यायुधं दहेत्। भूदीपदेवीरूपस्त्वं कर्मसाक्षीः विघ्नगत यावत् कर्मसमाप्तिः स्यात् तावत् त्वं सुष्ठुरो भव। दीपाधारयन्त्रार्वः महालक्ष्मीर्मा षोडशोपचारपूजा समर्पयामि। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तरे। करिष्यमाणकर्मणः निर्विघ्नेन परिसमाप्त्यर्थं श्रीमहागणपतिप्रसादसिद्ध्यर्थं महागणपतिपूजां करिष्ये। ॐ हस्ते दूर्वाक्षतां गृहीत्वा गणपतिं ध्यायेत्। ॐ गणानां त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनशृण्वन्वतिभिस्सीदसादनम्। ॐ भूर्भुवस्वरो ॐ श्रीमन्महागणाधीश्वरम् आवाहयामि। आवाहितमहागणाधीश्वराय नमः। सूखाय नमः एकदन्ताय नमः कपिलाय नमः गजकर्णकाय नमः लम्बोदराय नमः विकटाय नमः विघ्नराजाय नमः गणाधिपाय नमः धूम्रकेतवे नमः गणाध्यक्षाय नमः फालचन्द्राय नमः गजाननाय नमः महागणपतये नमः। द्वादशनामपूजां समर्पयामि। ध्यानं समर्पयामि आवाहनं समर्पयामि पाद्यं समर्पयामि अर्घ्यं समर्पयामि आचमनीं समर्पयामि स्नानं वस्त्रं धूपमाघ्रापयामि दीपं दर्शयामि। वनस्पतिरसोत्पन्नो गन्धाढ्यो धूपः आघ्रेयस्य देवानां धूपोऽयं पश्यतां धूपमाघ्रापयामि। साध्यं त्रिवर्धयुक्तमन्ययोजितं मया दीपं ग्रहाणदेवेश त्रैलोक्यविलापः दीपं दर्शयामि। नैवेद्यार्थे विश्वामित्र ऋषिः गायत्री छन्दस्विता देवता तत्सवितुर्वरेण्यं भर्गो देवश्रीमहि धियो यो नः प्रचोदयात् अमृते भव। सत्यं त्वर्तेन परिषिञ्चामि
महागणपतये नमः नैवेद्यार्थेदं कदलीफलन्तमहानैवेद्यनिवेद्यामृतमस्तु अमृतोपस्महे स्वाहा ओम प्राणाय स्वाहा प्राणाय स्वाहा व्यानाय स्वाहा उदानाय स्वाहा आत्मानाय स्वाहा ओम ब्रह्मणे स्वाहा कृपया परिरक्ष्यामध्येमध्ये अमृतपानीयं समर्पयामि समर्पितकदलीफलन्तमहानैवेद्यं विसर्जयामि तृप्तिरस्तु कुम्भोदरार्म तृप्तिरस्तु ईश्वर्चितमस्तु ओम क्षेत्रस्याधिपतिं प्रार्थयेत् ओम क्षेत्रस्य पतिनामजगं हिते देव जजांसि नामश्वं पोषयित्मासनो वृणादीर्षे क्षेत्रपालाय नमः वास्तोष्पदे प्रतिजानीह्यस्मान् स्वावेशो अनमीवो भवानः यत्ते महे प्रतिदन्नो जुहस्वशन्न एथिद्विपदे सन्तस्पदे अमीवः वास्तोष्पदे विश्वारूपाण्या विशन् सखा आस्वेव एधिनः गणपतिक्षेत्रपालवास्तोष्पदिभ्यां नमः प्रार्थयामि नमस्करोमि हिरण्यगर्भस्समवर्तनाग्रे भूतस्य जातः प्रतिरेक आसीत् सदाधार पृथिवीं जापते माङ्गस्मै देवाय हविषा विधेमा स्वर्णपुष्पदक्षिणां समर्पयामि सुमुखश्चैकरन्दश्च कपिलो गजकर्णकः लम्बोदरश्च विकटो विघ्नराजो गणाधिपः धूम्रकेतुर्गणाध्यक्षः बालचन्द्रो गजाननः द्वादशैतानि नामानि पठेषु विद्यारम्भे विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तरे ओम स्वस्ति श्री कृष्ण कृष्णाद्य भगवतो महापुरुषस्य वासुदेवस्य विष्णोराज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयपरार्धे श्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भारतवर्षे भरतखण्डे महामेरोर्दक्षिणे पार्श्वे गोदावर्याः गोकर्णमण्डले शालिवाहनशकवर्षे बौद्धावतारे अस्मिन् वर्तमानेन व्यावहारिके प्रभवादिषष्टिसंवत्सराणां मध्ये क्रोधिनावन्वत्सरस्य दक्षिणाजने वर्षऋतौ श्रावणमासे शुक्लपक्षे कृष्णपक्षे अद्य प्रतिपत्यां तिथौ वासरस्तु भौमवासरयुक्तायां शुभवार शुभयोग शुभकर्ण शुभतिथि शुभनक्षत्रयुक्तायाम् एवं गुणविशेषणविशिष्टायां शुभतिथौ मम उपात्तदुरितक्षयद्वारा श्रीपरमेश्वरप्रीत्यर्थम् अनादि अविद्यावासनया प्रवर्तमाने अस्मिन् महति संसारचक्रे विचित्राभिः कर्मगतिभिः विचित्रासु अनेकासु पशुपक्षिमृगादियोनिषु पुनः पुनः अनेकधा जनित्वा केनापि पुण्यकर्म विशेषण इदानीन्तनमनुष्ये द्विजन्मविशेषं प्राप्तवतोः दिलीपनामधेयस्य आश्लेषानक्षत्रे जातस्य लियान्शनामधेयस्य भरणीनक्षत्रे जातस्य मञ्जुनाथनामधेयस्य पुनोसोनक्षत्रे जातस्य कुमारस्वामिनामधेयस्य आर्द्रानक्षत्रे जातस्य सतीश बी नामधेयस्य शतभिषानक्षत्रे जातस्य ज्योतिनाम्न्याः अश्विनीनक्षत्रे जातायाः रम्यानाम्न्याः चित्तानक्षत्रे जातायाः श्रीनिवासनामधेयस्य श्रवणानक्षत्रे जातस्य गन्धर्वनामधेयस्य धनिष्ठानक्षत्रे जातस्य मनोजनामधेयस्य मखानक्षत्रे जातस्य लोकेशनामधेयस्य भरणीनक्षत्रे जातस्य षण्मुखप्पनामधेयस्य ज्येष्ठानक्षत्रे जातस्य अभिषेकनामधेयस्य मूलानक्षत्रे जातस्य ज्याम्करेश्वरनामधेयस्य आर्द्रानक्षत्रे जातस्य सहनानाम्न्याः अश्विनीनक्षत्रे जातायाः बसवराजनामधेयस्य धनिष्ठानक्षत्रे जातस्य लोकेशनामधेयस्य भरणीनक्षत्रे जातस्य प्रणव लक्ष्मीकान्तनामधेयस्य पाटीलनामधेयस्य रेवतीनक्षत्रे जातस्य नेत्रावतीनाम्न्याः रुणाधानक्षत्रे जातस्य कृष्णप्पनामधेयस्य मृगशिरानक्षत्रे जातस्य शशाङ्कनामधेयस्य मृगशिरानक्षत्रे जातस्य लोकेशनामधेयस्य भरणीनक्षत्रे जातस्य गुरुसिद्ध रेवप्पमाळगिनामधेयस्य धनिष्ठानक्षत्रे जातस्य शिवय्य गंगाधर बरगिमठनामधेयस्य ज्येष्ठानक्षत्रे जातस्य मञ्जुळा बसवराज हत्ररकिनामधेयस्य हत्तरकिनाम्न्याः विशाखानक्षत्रे जातायाः बन्दीगौडनामधेयस्य अनुराधानक्षत्रे वश्चीकनाशो जातस्य रूपा पदमगुण्डनामधेयस्य पुनोसोनक्षत्रे जातायाः अमरेशनामधेयस्य मृगशिरानक्षत्रे जातस्य श्वेताशरत्नाम्न्याः जनिष्ठानक्षत्रे जातायाः रामेश्वर देवदास पतंगे नामधेयस्य स्वातिनक्षत्रे जातस्य रुहानीनाम्न्याः स्वातिनक्षत्रे जातायाः अश्वत्थ डी रई नामधेयस्य आर्द्रानक्षत्रे जातस्य हरीश नामधेयस्य पुष्यानक्षत्रे जातस्य सान्निध्यानाम्न्याः शतभिषानक्षत्रे जातायाः वैष्णव श्रीकान्त नामधेयस्य रोहिणीनक्षत्रे जातस्य चन्द्रकान्त भीमप्प भोसले नामधेयस्य पुष्यानक्षत्रे जातस्य चिरन्वीनाम्न्याः अश्विनीनक्षत्रे जातायाः सुब्रह्मण्यशर्मणः रेवतीनक्षत्रे जातस्य मंजुनाथनामधेयस्य आर्द्रानक्षत्रे जातस्य रेखा पदमगुण्डनामधेयस्य मूलानक्षत्रे जातस्य मधुसूदननामधेयस्य मखानक्षत्रे जातस्य नागराज मल्लिकार्जुन
सुणगार्नामधेयस्य पुनसोर्क्षत्रे जातस्य मंजुनाथनामधेयस्य श्रीनक्षत्रे जातस्य सन्दीपनामधेयस्य श्रवणानक्षत्रे जातस्य शाम्भवी गलगलिनामधेयस्य नाम्न्याः श्रीनक्षत्रे जातायाः सात्वी स्वाति नाम्न्याः पूर्वाभाद्रानक्षत्रे जातायाः लीलावती नाम्न्याः भरणीनक्षत्रे जातायाः विश्वनाथशेट्टिनामधेयस्य रोहिणीनक्षत्रे जातस्य मल्लप्प अप्पण्णशेट्टिनवर्णामधेयस्य मखानक्षत्रे जातस्य वरसिंगय्यनामधेयस्य कृत्तिकानक्षत्रे जातस्य भरतेश कुमारगौडनामधेयस्य उत्तराफल्गुनीनक्षत्रे जातस्य चन्द्रशेखरनामधेयस्य रेवतीनक्षत्रे जातस्य सचिन् मेळकुन्दिनामधेयस्य उत्तराफल्गुनीनक्षत्रे जातस्य जयरामनामधेयस्य उत्तराषाढानक्षत्रे जातस्य जयश्रीनाम्न्याः उत्तराषाढानक्षत्रे जातायाः अक्कमहादेवी षण्मुख तोटगीनामधेयस्य पूर्वाषाढानक्षत्रे जातस्य श्वेताराम्न्याः श्रवणानक्षत्रे जातस्य मंजुनाथनामधेयस्य उत्तराषाढानक्षत्रे जातस्य शिल्पानाम्न्याः श्रवणानक्षत्रे जातायाः मैत्रीगौडनामधेयस्य मखानक्षत्रे जातस्य ललितानाम्न्याः भरणीनक्षत्रे जातायाः कृष्णय्यनामधेयस्य भरणीनक्षत्रे जातस्य दिनेशनामधेयस्य रेवतीनक्षत्रे जातस्य आकेश आशा लोकेश हिन्दरिनामधेयस्य रेवतीनक्षत्रे जातस्य हितेश दिनकर प्रेमीनाम्न्याः पुष्यानक्षत्रे जातस्य अभिषेक तलवारनामधेयस्य हस्तानक्षत्रे जातस्य बसवराजप्पनामधेयस्य पूर्वाषाढानक्षत्रे जातस्य ज्योति संगरनामधेयस्य मखानक्षत्रे जातस्य डेक्कळनामधेयस्य अद्दूरी डेक्कळनामधेयस्य अश्विनीनक्षत्रे जातस्य उमादेवीनाम्न्याः पुष्यानक्षत्रे जातायाः शिवय्य श्रीनाथनामधेयस्य श्रवणानक्षत्रे जातस्य योगीशनामधेयस्य मूलानक्षत्रे जातस्य हरीशनामधेयस्य पुष्यानक्षत्रे जातस्य शिवानंद बसप्प सूर्यवंशीनामधेयस्य पुष्यानक्षत्रे जातस्य लक्ष्मीनारायणनामधेयस्य अश्विनीनक्षत्रे जातस्य त्रिकुल पार्वती बरवाडनाम्न्याः चित्तानक्षत्रे जातायाः बसवराजनामधेयस्य गाळपूजनामधेयस्य हस्तानक्षत्रे जातस्य चेतननामधेयस्य मञ्जूनाम्न्याः आर्द्रानक्षत्रे जातस्य विनयकुमार विनय राजशेखर मठपतिनामधेयस्य श्रवणानक्षत्रे जातस्य शान्तकुमारीनाम्न्याः श्रवणानक्षत्रे जातायाः चन्द्रकान्त चित्रकारनामधेयस्य मूलानक्षत्रे जातस्य साक्षी शिवय्य भरगिमठनामधेयस्य उत्तराषाढानक्षत्रे जातस्य रामराज उर्स नामधेयस्य चित्तानक्षत्रे जातस्य सिद्धराज बीर नामधेयस्य सिद्धराज बी आर नामधेयस्य शतभिषानक्षत्रे जातस्य यशस्विनीनाम्न्याः ज्येष्ठानक्षत्रे जातायाः कामेश्वर यादव नामधेयस्य मृषरानक्षत्रे जातस्य सृष्टि शिवय्य बरगिमठनामधेयस्य अश्विनीनक्षत्रे जातस्य अभयचन्द्रनामधेयस्य हस्तानक्षत्रे जातस्य सर्वेषां सहकुटुम्बानां क्षेमस्थैर्यवीर्यभयाजुरारोग्य ऐश्वर्यावृद्ध्यर्थं धर्मार्थकाममोक्षाख्य चतुर्विधफलपुरुषार्थसिद्ध्यर्थं समस्तविधसौभाग्यप्राप्त्यर्थं विशेषतः इह जन्मनि जन्मजन्मान्तरे वा बाल्यकौमारयौवनवार्धकेषु जाग्रत्स्वप्नसुप्तावस्थासु मनोवाक्काय कर्मेन्द्रिय ज्ञानेन्द्रिय व्यापारैः कामक्रोधलोभमोहपदमात्सर्यादिभिः सम्भावितानाम् अस्मिन् जन्मनि पूर्वजन्मनि जन्मजन्मान्तरेषु च ब्रह्महत्यासुरावानस्वर्णस्तेज गुरुतल्पगमन उद्भूतानां समरूपपातकानां निक्षिप्तायाः शरणागतायाः प्रपराजितायाः संसर्गनिमित्तानाम् असत्प्रतिग्रह वृक्षच्छेद धान्यरोप्यपरुस्तेज शूद्रप्रेष्यत्व अन्तहीनसख्यसुतत्यागदार विक्रय मातृद्रोह पितृद्रोह गुरुद्रोह स्वामिद्रोह कृतघ्नत्व निष्ठुर भाषण क्षेत्रहरणादि आतताजित्वदोषपरिहारार्थं दत्तापहरण प्रेष्यत्व विघातन परवञ्चन परनिन्दन परधन परदारापहरण मांसादि निषिद्धभक्षण निमित्तानां दारहस्त्य पंचमहायज्ञादि अकर्ण निमित्तानां महापातकानां अतिपातकानां उपपातकानां समपातकानां संकलीकरणानां मलिनीकरणानां अपात्रीकरणानां जातिभ्रंशकरणानां प्रकीर्णकानां जाग्रतः सकृत्कृतानां अज्ञानतश्च अभ्यस्तानां निरन्तराभ्यस्तानां चिरकालाभ्यस्तानाम् एवं नवानां नवविधानां बहूनां बहुविधानां सर्वेषां पापानाम् अपनोदनार्थं महादेवादीनां प्रसारसिद्ध्यर्थम् आदित्यात्मक श्रीरुद्रप्रसारसिद्ध्यर्थं शरीरे वर्तमानवर्तिष्यमाण समस्तरोगपीठपरिहारद्वारा क्षिप्र आरोग्यसिद्ध्यर्थम् इष्टदेवता कुलदेवता प्रसारसिद्ध्यर्थं प्रसादेन करिष्यमाण कर्मणः अतिशयफलसिद्ध्यर्थं परेः कृत क्रियमाण करिष्यमाण सकल मंत्रतंत्रयंत्रौषधविषजोन्न प्रयोग कृत्याजनित सकल उपद्रवशान्त्यर्थम् आध्यात्मिक आदिदैविक आदिभौतिक नवदवजनित तावत्रयनिवृत्त्यर्थं गृहे वसतां विपदां चतुष्पदां च नीरोग्यशताजुष्यसिद्ध्यर्थं
पुत्रपौत्रधनधान्यतेजो लक्ष्म्यादि सकलसम्पत्समृद्ध्यर्थम् श्रीबसवेश्वरक्षेत्रे सान्निध्याभिवृद्धिपूर्वक नित्योत्सव पक्षोत्सव मासोत्सव संवत्सरोत्सवादीनां दिने दिने अभिवृद्ध्यर्थम् बसवेश्वरक्षेत्रे सङ्कल्पितजीर्णोद्धारकार्यः निर्विघ्नेन परिसमाप्त्यर्थं श्रीबसवेश्वरस्य पूर्ण अनुग्रहप्रसादसिद्ध्यर्थं श्रीपरमेश्वरप्रीत्यर्थम् अतिरुद्रमहायागमहाप्रायश्चित्तमङ्गलशिवाराधनं च अक्षरकोटिजपयज्ञाराधनं कर्म करिष्ये। ओम इदानीं शिवाराधनं कर्म करिष्ये निर्विघ्नेन परिसमाप्त्यर्थं गणपतिप्रार्थनं करिष्ये। ओम भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्जत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः यशेव देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ओं नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेऽस्तु लम्बोदरायैकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमः। महागणपतये नमः। प्रार्थनां समर्पयामि। ओं नमो हिरण्यवाहवे सेनान्ये दिशां च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्मिञ्जराय ऋषीमते पथीनां पतये नमो नमो वृक्षाय विभ्राधिनेन्नादां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राय तथापिने क्षेत्राणां पतये नमो नमः सूतायाहञ्चायवनानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय वृक्षाणां पतये नमो नमो भुवन्तये वारिवस्त्राय औषधीनां पतये नमो नमः उच्चैर्घोषाय कृण्वते वृक्षीणां पतये नमो नमः स्थवीताय धापते सत्त्वनां पतये नमः नमः सहमानाय निर्व्याधीनां पतये नमो नमः सकुधाय निषङ्गिणे स्तेनानां पतये नमो नमो निषङ्गिण ईशुषिमते तस्कनानां पतये नमो नमो वञ्चते परिवञ्चते स्तायूनां पतये नमो नमो निचैरवे प्रसनाजारण्यानां पतये नमो नमः श्रीकाविभ्यो दिशागन्भ्यो मुष्णतां पतये नमो नमो शिवभ्यो नक्तञ्जरद्भ्यः प्रगन्धानां पतये नमो नमः उष्णीषिणे किरीटराजकुलुञ्चानां पतये नमो नमः ईशवद्भ्यो तन्वाविभ्यश्च वो नमो नमः आत्मादेभ्यः प्रतिधानेभ्यश्च वो नमो नमः आयच्छद्भ्यो विसृजद्भ्यश्च वो नमो नमोऽस्यद्भ्यो विद्युद्भ्यश्च वो नमो नमः आसीदेभ्यश्च दानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः स्वभाभ्यः सभापतिभ्यश्च वो नमो अश्वेभ्योऽश्वपतिभ्यश्च वो नमः नम आव्याधिनीभ्यो विद्यन्तेभ्यश्च वो नमो नमः उगणाभ्यस्त्रगंहतेभ्यश्च वो नमो नमः गृच्छेभ्यो गृच्छपतिभ्यश्च वो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो गणेभ्यो गणपतिभ्यश्च वो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो भाभ्यक्षुल्लकेभ्यश्च वो नमो रथिभ्यो रथेभ्यश्च वो नमो रथेभ्यो रथपतिभ्यश्च वो नमो सेनाभ्यश्च वो नमो नमः क्षत्रभ्यः संग्रहेतृभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः कुल्लिष्टेभ्यो निषादेभ्यश्च वो नमो नमः ईशुकृद्भ्यो धन्वकृद्भ्यश्च वो नमो मृगजुभ्यस्वनिभ्यश्च वो नमो नमस्वभ्यस्वपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च इति कंठाय च नमः कपर्दिने च व्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिपिविष्टाय च नमो वीधिस्तमाय च सुपते च नमो ह्रस्वाय च वामनाय च नमो बृहते च पुरुषीजते च नमो वृद्धाय च संवृद्धने च नमो अग्रिजाय च प्रथमाय च नमः आसवे चादिनाय च नमः शीघ्रजाय च हेभ्याय च नमः ऊर्व्याय च वस्पन्द्याय च नमः स्रोतस्याय च वीक्ष्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परराय च नमो मध्यमाय च अपकृद्धाय च नमो जघन्याय च बुद्ध्याय च नमः सोऽभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमः उर्वर्याय च खल्याय च नमः श्लोक्याय च अवसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेडाय च आश्रुथाय च नमः शूराय चावभिन्दते च नमो ब्रह्मिणे च परूथिरे च नमो बिर्मिणे च कवचने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो धृष्णवे च प्रवृषाय च नमो
भूताय च प्रहिताय च नमो निषङ्गणे ते श्रीमते च नमस्तीक्ष्णे समेतायुधने च नमः स्वायुधाय च सुधन्मने च नमस्कृत्याय च पथ्याय च नमः काट्याय च दीप्याय च नमः सूद्याय च शरस्याय च नमो नाद्याय च वैशीकाय च नमः कूप्याय च वत्याय च नमो वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नमः एभ्यजाय च दत्याय च नमो वात्याय च रेष्मिजाय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्थाय च कूल्याय च नमः पार्याय च पार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आचार्याय च लाद्याय च नमः षष्ट्याय च फैन्याय च नमः सिकत्याय च प्रवाह्याय च नम ईरण्याय च प्रपथ्याय च नमः किगुंशिलाय च क्षरणाय च नमः कवर्धने च पुनस्तुते च नमो गोष्ठ्याय च गृह्याय च नमः कल्प्याय च गेह्याय च नमः काट्याय च यह्वरेष्ठाय च नमो हृदयाय च निवेष्ठाय च नमः स्वागुंसव्याय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमो लोप्याय चोलप्याय च नमः ऊर्व्याय च शौर्याय च नमः पर्याय च कर्णषद्याय च नमोपगुणबाणाय चाभिघ्नते च नमः आख्यते च प्रख्यते च नमो वह्किरिकेभ्यो देवानागुंसुदेभ्यो नमो क्षीणकेभ्यो नमो विषन्मुखेभ्यो नमः आनिर्हतेभ्यो नमः आमीवत्केभ्यः ओम शांति शांति शांति। ओम सहस्राणि सहस्रता बाहुवोस्तव हेतजः तासाभीशानो भगवः पराचीरावखाकृति सहस्राणि सहस्रशोजे रुद्राधिभूम्यां तेषाकुं सहस्रजोजने वधन्वारिन्मसि ओम भूर्भुवस्वरों साम्ब सदाशिवरुद्राय नमः आवाहयामि आवाहित साम्ब सदाशिवरुद्राय नमः ध्यानं समर्पयामि आवाहनं समर्पयामि पाद्यं समर्पयामि अर्घ्यं समर्पयामि आचमनीयं समर्पयामि स्नानं करिष्ये। ओम नमो भगवते रुद्राय हरिः ओम नमस्ते रुद्रमञ्जम उतोदयिषवे नमः नमस्ते अष्टधन्वने बाहुभ्यामुदते नमः यात ईशु शिवतमा शिवं बभूवते धनुः शिवा शरव्या जातवतजानो रुद्रमणया याते रुद्रशिवा तनूरघोरापापकाशनी सजानस्तनुवाशन्तमया गिरिशन्ताभिताकशैः यामिषं गिरिशन्तहस्ते विपुरुषस्तवे शिवाङ्गिरित्रतां गुरुमाहिकं श्रीः पुरुषं जगत् शिवे नवतसा त्वा गिरीशाच्छावदामसि यथा नः सर्वमिज्जगदजक्ष्मकं सुमनासत् अद्य बोधदधि वक्ता प्रथमो दैव्योऽभिषक् अहीगिस्तसर्वान् सर्वा अष्टजातुधान्यः असौ यस्ताम्रो अरुण उत बभ्रस्सुमङ्गलः ये देवागं रुद्राभितो दिक्षुषिताः सहस्रशो वैशाखं फेड ईमहे असौ यो वसत्पतिनीलग्रीवो विलोषितः उतैनं गोपा अदृशन्नदृशन्नदहार्यः उतैनं विश्वाभूतानुदृष्टोर्लयातिरः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीठुरे अथो ये अस्य तत्त्वानोहन्तेभ्यो करन्नवः प्रमुञ्च धन्वनस्तुभजोरार्त्मजोर्जां याश्च ते हस्त इषवः पराता भगवो वप अवतत्यधनुष्पगं सहस्राक्षरसेषुते निशीर्यषड्यानां मुखा शिवो न स्वनाभ विद्यन् तनुः कपर्दिनो विशञ्जो बाणवागुंसा अनेशन्नस्येष आभुरस्य निषङ्गतिः याते हेतर्मेषुष्टवहस्ते बहुवते तनुः प्रजास्मान् विश्वतस्तुमजक्ष्मता परिभुजा नमस्ते अस्त्वायुधाजानातदाय विष्णवे उभाभ्यामुतते नमो बाहुभ्यां तव धन्वने परिते धन्वनो हेतिरस्मान् मरणक्तो विश्वतः अथो य ईशुधिस्तवारे अस्मन्निधेषितं शम्भवे नमः नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय सर्वेश्वराय सदाशिवाय शङ्कराय मृत्युञ्जयाय श्रीमन्महादेवाय नमः नमो हिरण्यबाहवे सेनान्ये दिशां च प्रते नमो नमः वृक्षेभ्यो हरिकेशेभ्यः पशूनां प्रते नमो नमः सत्कुञ्जराय ऋषीपते पथीतां प्रते नमो नमो वक्रजाय विद्याधिलेन्द्राणां प्रते नमो नमो हरिकेशायोपवीतिने पुष्टानां प्रते नमो नमो भवस्य हेत्यै जगतां प्रते नमो नमो रुद्राय दाविने क्षेत्राणां
पतये नमो नमः सूताय हन्त्याय वनानां पतये नमो नमः रोहिताय स्थापतये वृक्षाणां पतये नमो नमः मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो भवन्तये वारिवस्त्राय औषधीनां पतये नमो नमः उच्चैर्घोषाय क्रन्दजदेवतीनां पतये नमो नमः हरिताय धावते तत्त्वनां पतये नमः नमः सहमानाय निर्व्याधिन आव्याधनीनां पतये नमो नमः ककुभाय निषङ्गिणे स्तेनानां पतये नमो नमः निषङ्गिण इषुधिमते तस्कराणां पतये नमो नमः वञ्चते परिवञ्चते स्ताजोनां पतये नमो नमो निचेतवे प्रजनायारण्यानां पतये नमो नमः श्रकाभिभ्यो जिघागम्भ्यो उष्णतां पतये नमो नमो शिवद्भ्यो रक्तञ्जरद्भ्यप्रगन्तानां पतये नमो नमः उष्णीषणे गिरिचरारकुलुञ्चानां पतये नमो नमः इषुवद्भ्यो तन्वाविद्भ्यश्च वो नमो नमः आतन्वादेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आयच्छद्भ्यो विहृदद्भ्यश्च वो नमो नमो सद्भ्यो विद्यद्भ्यश्च वो नमो नमः आसीनेभ्यश्च दानेभ्यश्च वो नमो नमः सपद्भ्यो जाग्रद्भ्यश्च वो नमो नमः तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यश्च भावदिभ्यश्च वो नमो अश्वेभ्योऽश्वपदिभ्यश्च वो नमः नमः आव्याधिनेभ्यो विविध्यन्तेभ्यश्च वो नमो नमः उगणाभ्यश्च गुंसेभ्यश्च वो नमो नमः वृक्षेभ्यो वृक्षपदिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपदिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्याक्षुल्लकेभ्यश्च वो नमो नमो ऋषिभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपदिभ्यश्च वो नमो नमः सेनाभ्यश्चेनानिभ्यश्च वो नमो नमः क्षत्रभ्यः संग्रहेतुभ्यश्च वो नमो नमः तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कन्मारेभ्यश्च वो नमो नमः कुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः इषकृद्भ्यो दन्नकृद्भ्यश्च वो नमो नमो मृगजुभ्यश्च वो नमो नमः श्वभ्यश्च पदिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च श्रीकण्ठाय च नमः कमृद्धिने च व्युत्पकेशाय च नमः सहस्राख्याय च शतधन्वने च नमो गिरिशाय च शिबिविष्टाय च नमो मीषुष्टमाय च शुमने च नमो ह्रस्वाय च वामनाय च नमो बृहते च वृषीजसे च नमो वृद्धाय च संवृद्धने च नमो अग्रिजाय च प्रथमाय च नमः आशवेतादिनाय च नमः शीघ्रियाय च शीभ्याय च नमः ऊर्व्याय च वत्सल्याय च नमः स्रोतस्याय च दीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च वरदाय च नमो मध्यमाय च अपकल्पाय च नमो जघन्याय च बुद्धियाय च नमः सोऽभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमः उर्वर्याय च खल्याय च नमः श्लोक्याय च अवधान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय च आश्रुताय च नमः शूराय च वभिन्दे च नमो वर्मिणे च वरूथिने च नमो विल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो धृष्णवे च प्रवृषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिणे च श्रीमते च नमस्तीक्ष्णे च वेदायुधने च नमः स्वायुधाय च सुधन्वने च नमः श्रोत्याय च पथ्याय च नमः कात्याय च नीत्याय च नमः सूद्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः पूप्याय च वट्याय च नमो वर्ष्याय च वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नमः ऐन्द्रजाय च रप्याय च नमो वात्याय च रेष्मिनाय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमः साम्राय च अरुणाय च नमः शङ्गाय च वशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय च नमः शम्भवे च भजोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्थ्याय च कूल्याय च नमः पार्याय च पार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आतार्याय च आद्याय च नमः शिष्याय च फेन्याय च नमः श्रीकत्याय च प्रवाह्याय च नमः इरण्याय च प्रपथ्याय च नमः किगुंसिलाय च क्षयणाय च नमः कवर्धने च पुरस्पदे च नमो गोष्ठ्याय च गृह्याय च नमः कल्प्याय च गेह्याय च नमः कात्याय च गह्वरेष्ठाय च नमो हृदयाय च निवेष्ठ्याय च नमः पाकं सुव्याय च रदस्याय च नमः शुष्याय च हरित्याय च नमो लोप्याय चोलप्याय च नमः ऊर्व्याय च सौर्म्याय च नमः पर्ण्याय च पर्णशद्याय च नमोपगुरमाणाय चाभिघ्रते च नमः आक्षिरते च प्रक्षिरते
च नमो वक्किरिकेभ्यो देवानागम्भुजेभ्यो नमो विक्षीणकेभ्यो नमो विचिन्नकेभ्यो नम आनिर्हतेभ्यो नम आमीवत्केभ्यः द्रापे अंसस्तरे दरिद्रन्नीललोहिता येषां पुरुषाणामेषां पशूनां बाधेर्मा रोमो येषां किञ्चनामवत् याते रुद्रशिवा तनो शिवा विश्वाह भेषति शिवा रुद्रस्य भेषति ददानो जीवसे इमागुं रुद्राय तपसेकपत्तिने क्षरद्वीराज प्रभरामहे मतिं यथा नश्यमसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरं मृडानो रुद्रोतनो वयस्कृते क्षरद्वीराज नमसा विधेमते यच्छन्दयोष्टमरुराजते पिता ददश्यामतवरुद्रप्रणीतौ मानो महान्तपुतमानो अर्भकं मान उक्षन्तपुतमानो उक्षितं मानोवधे पितरं बोधवातरं प्रजामानस्तनगो रुद्रवीरिषः मानस्तोकेतनजयमान आयुषिमानो गोषमानो अश्वेषुरीरिषः वीरान्मानो रुद्रभावितोधेरः विष्णुन्दो नमसा विधेमते आरात्ते गोघ्नवतपूरुषघ्ने क्षितद्वीराय सुन्दमस्मेते अस्तु रक्षाचरो अधिदेव ब्रूह्यधाचरश्रम यच्छद्विवरहाः स्तुहि श्रुतङ्गर्तसदञ्जुवानं मृगन्नभीमुपहत्तमुग्रम् मृडाचरित्रे रुद्रस्तमानो अन्यन्ते अस्मन्निवपन्तु सेनाः परिणो रुद्रस्य हेतर्वृणक्परित्वेषस्य धर्मतिरखायोः अवस्थिता भगवद्धस्तनुष्वमीत्यस्तोकाय तनजाय वृणजा नीढुष्टमशिवतमशिवो न सुमना भव परमे वृक्ष आजुसंविधाय कृत्यं वसान आचरपिनाकं बिभ्रतागहि विकिरितविलोहित नमस्ते अस्तु भगवः यास्ते सहस्रं हेतयोऽन्यमस्मन्निवपन्तुताः सहस्राणि सहस्रधा बाहुवोस्तव हेतजः तासामीशानो भगवः परातीनामुखाकृति सहस्राणि सहस्रशोजे रुद्राधिभूम्यां तेषागुं सहस्रजोदरे वसन्त्वारिन्मसि अस्मिन् महत्तिर्णवे अन्तरिक्षे भवाधि नीलग्रीवाश्यतिकण्ठा सर्वाधः क्षमातराः नीलग्रीवाश्यतिकण्ठादिवगुं रुद्रा उपश्रिताः ये वृक्षेषु सत्पञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतजो विशिखासक्कवर्दिनः ये अन्नेषु प्रसिद्ध्यन्ति पात्रेषु भगवतोजनान् ये पथां पतिरक्षर ऐलभृताजिद्विरः ये तीर्थानि प्रचलन्ति शिखावन्तो निषङ्गिणः य एतावन्तश्च भूयागं सहस्रदिशो रुद्राविदस्थिरे तेषागं सहस्रजोजने वसन्त्वारिन्मसि नमो रुद्रेभ्यो जय पृथिव्यां ये अन्तरिक्षे जय दिविजेषामन्तं वातो वर्षविषवस्तेभ्यो दशप्राचीर्दश दक्षिणा दश प्रदेचीर्दशोदीतीर्दशोर्द्वास्तेभ्यो नमस्ते नो वृडयन्तु तेजं विष्णोजस्थलोद्वेष्टितं ओजम्भेरसामि हर नमः पार्वतीपदजे हर हर महादेव त्र्यम्बकं यदामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् एते सहस्रमयुतं पाशामृत्योमर्त्याय हन्तवे तान् यज्ञस्य भाजजा सर्वान् वेदामहे मृत्यवे स्वाहा ॐ नमो भगवते रुद्राय विष्णवे मृत्युर्मे पाहि सदाशिवो महाभिषेकस्नानं समर्पयामि वस्त्रं समर्पयामि उपवीतं समर्पयामि आभरणं समर्पयामि गन्धान् समर्पयामि अक्षतान् समर्पयामि पुष्पाणि च समर्पयामि नामपूजां करिष्ये ओं वावायी नमः ज्येष्ठायै नमः रौद्रै नमः काल्यै नमः कर्वेकलन्यै नमः बलवेकलन्यै नमः बलप्रमथिन्यै नमः मनोन्मन्यै नमः नवशक्तिपूजां समर्पयामि ओं नमो भगवते सर्वभूतात्मने सकलगुणशक्तियुक्ताय योगाय योगपद्मपीठात्मने नमः सुवर्णपीठं कल्पयामि स्वात्मसमस्तवचं शुद्धं त्वामद्य परमेश्वर अरण्यामि हव्याशं मूर्त्यामावाहयाम्यहम् ओं भूर्भुवस्वरों सशक्तिसाङ्गसायुधवाहन सपरिवार सर्वालङ्कारभूषितश्री सांब सदाशिवरुद्राय नमः ओं भूर्भुवस्वरों आवाहयामि आवाहितो भव संस्थापितो भव सन्निहितो भव निरुद्धो भव अवगण्डितो भव प्रतीक्ष्णो भव व्याप्तो भव स्पन्दवरदो भव क्षमस्वासान्निध्यं गुरु ओं तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् इदमर्घ्यमिदमर्घ्यं वामरे वृषे पङ्क्तिश्चिन्नः सदाशिवरुद्रो देवता बिभ्रद्दोर्भिकुठारं मृगभजमरो प्रसन्नो महेशः नानालङ्कारदीप्तं सरसितनिलयो व्याघ्रधर्मात्मवासाः ध्येयो मुक्तापरागा मृतरसकलिता त्रिप्रभः पञ्चवक्त्रः त्र्यक्षः कोटिरकोटिघटितधुनिरोच्चष्कलोत्तुङ्गममरिः लं पृथिव्यात्मनेर्मगन्धङ्प्यामि आकाशात्मनेर्मपुष्पङ्प्यामि वायुवात्मनेर्महाधूपङ्प्यामि क्षमवृतात्मनेर्मः नैवेद्यङ्प्यामि सोमात्मनेर्माताम्बूर्मसमर्पयामि
गन्धादिपञ्चोपचारि सम्पूज्य सकलाराधनैः स्वर्तितमस्तु। द्वादशनामपूजां करिष्ये। महादेवाय नमः, महेश्वराय नमः, शङ्कराय नमः, वृषभध्वजाय नमः, कृत्तिवासदे नमः, कामाङ्गनाशनाय नमः, देवदेवेशाय नमः, श्रीकण्ठाय नमः, हराय नमः, पार्वतीपतये नमः, रुद्राय नमः, शिवाय नमः। द्वादशनामपूजां समर्पयामि। साम्ब सदाशिवरुद्राय नमः, महागणाधीश्वराय नमः। ध्यानं समर्पयामि, आवाहनं समर्पयामि, पाद्यं समर्पयामि, अर्घ्यं समर्पयामि, आचमनीयं समर्पयामि, स्नानं वस्त्रं धूपमाघ्रापयामि, दीपं दर्शयामि। वनस्पतिरसोत्पन्नो गन्धाढ्यो धूपमुत्तमः आघ्रेयस्रवदेवानां धूपोऽयं प्रतिगृह्यतां। धूपमाघ्रापयामि, राज्यं परिवर्तनयुक्तमन्दिधायोजितं मया। दीपं ग्रहाणदेवेशात् त्रिलोक्यनिमितापः दीपं दर्शयामि। विश्वामित्र ऋषिः गायत्री छन्दस्सविता देवता तत्सवितुर्वरेण्यं भर्गो देवश्रीमहि धियो यो नः प्रचोदयात्। क्षम्ममृती भव सत्यं त्वर्तेन परिषिञ्चामि। महागणाधीश्वराय नमः, श्री साम्ब सदाशिवरुद्राय नमः। निवेद्यार्थेदं नालिकेरखण्डं च कदलीफलं च महानिवेद्यं निवेदयामि। तत्सदमृतमस्तु। अमृतो भस्मसि स्वाहा। ॐ प्राणाय स्वाहा, ॐ अपानाय स्वाहा, ॐ यानाय स्वाहा, ॐ उदानाय स्वाहा, ॐ समानाय स्वाहा, ॐ ब्रह्मणे स्वाहा। कृपया परिगृह्यतां। मध्ये मध्ये अमृतपानीयं समर्पयामि। महागणाधीश्वराय नमः, साम्ब सदाशिवरुद्राय नमः। समर्पितनालिकेरखण्डं च कदलीफलं च महानैवेद्यं विसर्जयामि। तृप्तिरस्तु। अधिकपुण्यफलप्राप्त्यर्थे वेदोक्तकर्पूरमङ्गलनीराजने विनियोगः। ॐ सद्यो जातं प्रपद्यामि, सद्यो जाताय वै नमो नमः। भवे भवेदाति भवे भवस्व मां भवोद्धवाय नीराजनदीपं दर्शयामि, क्षान्धारयामि। ॐ गणानां त्वा गणपतिं भवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनशृण्वन्नोतिभिः श्रीविघ्नेश्वराय नमः। नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय सर्वेश्वराय सदाशिवाय शङ्कराय मृत्युञ्जयाय श्रीमन्महादेवाय नमः। यो वेदादौ स्वरः प्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रगतिरेरस्य यः परः स महेश्वरः। वेदोक्तमन्त्रपुष्पाञ्जलिं समर्पयामि। यानि कानि च पापानि धर्मान्तरकृतानि जातानि तानि विनश्यन्ति प्रदक्षिणपदे पदे। पापोऽहं पापात्मा पापसम्भवः त्राहि मां कृपया देव शरणागतवत्सल। प्रदक्षिणनमस्कारादि सर्वोपचारपूजा समर्पयामि। पश्चात् प्रसन्नपूजां करिष्ये। महादेवाय नमः, महेश्वराय नमः, शङ्कराय नमः, वृषभध्वजाय नमः, कृत्तिवासने नमः, कामाङ्गनाशनाय नमः, देवदेवेशाय नमः, श्रीकण्ठाय नमः, हराय नमः, पार्वतीपतये नमः, रुद्राय नमः, शिवाय नमः। प्रसन्नपूजां समर्पयामि।
प्रसन्नार्घ्यं समर्पयामि। सुमुखाय नमः, एकदन्ताय नमः, कपिलाय नमः, गजकर्णकाय नमः, लम्बोदराय नमः, विकटाय नमः, विघ्नराजाय नमः, गणाधिपाय नमः, धूम्रकेतवे नमः, गणाध्यक्षाय नमः, बालचन्द्राय नमः, गजाननाय नमः, महागणपतये नमः। प्रसन्नपूजाप्रसन्नार्घ्यं समर्पयामि। यस्य स्मृत्याजना मोक्त्या पूजा यज्ञक्रियादिषु दूरं सम्पूर्णां याति सद्यो वन्दे तमच्युतम् इतः पूर्वं प्राणबुद्धिदेहधर्माधिकारतः जाग्रत्स्वप्नसुप्तवस्थासु मनसा वाचा कर्मणास्ताभ्यां पद्भ्यामुदरेण शिष्टा यत्स्मृतं यत्कृतं यद्दत्तं यदुक्तं यदाचरितं तत्सर्वं ब्रह्मार्पणं भवतु। अनेन मङ्गलशिवाराधनकर्मणा श्रीपरमेश्वरप्रीयतां तत्सद्ब्रह्मार्पणमस्तु। स्वस्ति श्रद्धां वेदां यशः प्रज्ञां विद्यां बुद्धिं श्रियं बलम् आयुष्यं देहमारोग्यं देहि मे परमेश्वर। ओम इडादे बहूर्मनुर्यज्जनेर्बृहस्पतिरुक्थावदानिषगं सृषद्विश्वे देवासु उक्तवाचः पृथिवीमातर्मामाहिगं सैर्मधुवनिष्ये मधुजनिष्ये मधुभक्ष्यामि मधुवदिष्यामि मधुपतीं देवेभ्यो वाचबुद्ध्यासकं शुश्रूषेण्यां मनुष्येभ्यस्तम्मा देवा अवन्तु शोभायै पितरोऽनुवदन्तु। ओम शांति शांति शांति। हरि ओम।